विहिसोतो रसृक्षतनेन्द्रन्देवममं सताः यत्रामदद्वृषा कपिरर्य पुष्टेषु मत्सखा विश्वस्मादिन्द्र उत्तराः पराहीन्द्रधावसि वृषा कपेरथि व्यथि नो अह प्रविन्दस्यन्यत्र सोमपीतये विश्वस्मादिन्द्र उत्तरः किमयं त्वां मृषा कपिश्चकार हरितो मृगाः यस्मा इरस्य सीदुन्वार्यो वा पुष्टिमद्वसु विश्वस्मादिन्द्र उत्तरः यमिमं त्वं मृषा कपिं प्रियमिन्द्राभिरक्षसि श्वान्नवस्य जम्भिषदपि कर्णे वराहयुर्विश्वस्मादिन्द्र उत्तरः प्रियातष्टानि मे कपिर्व्यक्ता व्यदूदुषल् शिरोन्नवस्य राविषन्न सुगन्धुष्कृते भुवं विश्वस्मादिन्द्र उत्तरः नमल् स्त्रीसुभसत्तरा न सुयाशुतरा भुवल् नमल् प्रतिच्यवीयसि न सख्युद्यमीयसि विश्वस्मादिन्द्र उत्तरः उवेः अम्बसुलाभिके यथे वाङ्गभविष्यति भसन्मे अम्बसक्थि मे शिरो मे वीव हृष्यति विश्वस्मादिन्द्र उत्तरः किं सुबाहोः स्वङ्गुरे पृथुष्टो पृथुजाघनेः किं शूरपत्निनस्त्वमभ्यमीषि वृषा कपिं विश्वस्मादिन्द्र उत्तरः अवीरामिव मामयं शरारुरभिमन्यतेः उताहमस्मि वीरिणीन्द्रपत्नीमरुत्सखा विश्वस्मादिन्द्र उत्तरः संहोत्रं स्म पुरा नारी समनं वावगच्छति वेधाः कृतस्य वीरिणीन्द्रपत्नी महीयते विश्वस्मादिन्द्र उत्तरः इन्द्राणी मासु नारिषु सुभगामहमश्रवम् न ह्यस्याः अपरञ्च न जरसा मरते पतिर्विश्वस्मादिन्द्र उत्तरः नाहमिन्द्राणिरारणसख्युर्वृषाकपेरृते यस्येदमप्यं हविः प्रियं देवेषु गच्छति विश्वस्मादिन्द्र उत्तरः वृषाकपायिरेवति सुपुत्र आदुशुस्नुषहेः धसत्त इन्द्र उक्षणः प्रियङ्काचिल्करं हविर्विश्वस्मादिन्द्र उत्तरः उक्ष्णो हि मे पञ्चदश साकं पचन्ति विंशतिम् उताहमद्मिपीव इदुभा कुक्षी प्रणन्ति मे विश्वस्मादिन्द्र उत्तरः वृषभो न तिग्मशृङ्गोऽन्धयूथेषु रोरुवल् मन्थस्त इन्द्रशंहृदेयन्ते सुनोति भावयुर्विश्वस्मादिन्द्र उत्तरः न शेषे यस्य रम्भतेऽन्तरासख्या कपृल् सेदीशे यस्य रोमशन्निषे दुषो विजृम्भते विश्वस्मादिन्द्र उत्तरः न शेषे यस्य रोमशन्निषे दुषो विजृम्भते सेदीशे यस्य रम्भतेऽन्तरासख्या कपृद्विश्वस्मादिन्द्र उत्तरः अयमिन्द्रवृषाकपी परस्वन्दं हतं विदल् असिंसूनान्नवञ्चरुमादेधस्यान आचितं विश्वस्मादिन्द्र उत्तरः
अयमेमि विचाकशद्विचिन्वन्दासमाहात्यम् पिबामि पाकसुत्वनोभिधीरमचाकशं विश्वस्मादिन्द्र उत्तरः धन्वचयत्क्रन्तत्रञ्च कतिस्वित्ता वियोजनाः नेदीयसो वृषा कपेस्तमेहि गृह उपविश्वस्मादिन्द्र उत्तरः पुनरेहि वृषा कपे सुविता कल्पया वहैः य एष स्वप्ननंशनोस्तमेषि पथा पुनर्विश्वस्मादिन्द्र उत्तरः यदुदञ्चो वृषा कपे गृहमिन्द्राय गन्दनाः क्वास्य पुल्वघो मृगः कमगञ्जनयोपनो विश्वस्मादिन्द्र उत्तरः परिशुरः नाम मानवी सारं ससूवविंशतिं भद्रं भलत्यस्या अभूद्यस्या उदरमामयद्विश्वस्मादिन्द्र उत्तरः